वेदवेद्ये परे पुंसि जाते दशरथात्मजे वेदप्राचेतसादासीत् साक्षाद् रामायणात्मना। नमस्कारः। अस्मिन् चलच्चित्रेऽहम् अकारस्योच्चारणे स्वविचारान् विवक्ष्यामि। ह्रस्वस्याकारस्योच्चारणे जनाः प्रमादं कुर्वन्ति बहुशः, विशिष्य कर्णाटकप्रान्तीयाः। अहमपि तस्मादेव देशात् आगतोऽस्मि, तत्रैव वृद्धः, अतः स्वानुभवेऽपि तं दोषम् अपश्यम्। कः दोषः? विकृतां सञ्जय उवाच इति वदन्ति। तत्र आ इति अन्ते यत् श्रूयते स वर्णः वस्तुतः दीर्घोऽस्ति। मात्रागणनां कुर्मश्चेत् दीर्घः आकारः अस्ति स। एवम् अन्ये जनाः ये भीष्टात् शृण्वन्ति अस्मदुच्चारणं, दोषं सम्यक् अभिजानन्ति। उदाहरणार्थं महाराष्ट्रस्य जनाः, केरलीयाः वा द्राविडाः अपि कदाचन जानन्ति, सम्यक् वदन्त्यपि। एवं भवद्भिः तत्र दोषः क्रियमाणः इति। सञ्जय उवाच इति वचने पश्यत आ इति यदुच्यते तदा मुखं बहु विवृतं भवति। आ आ आ एषः विवृतवर्णः दीर्घः आकारयोग्यः प्रयत्नः। किञ्च संस्कृते ह्रस्वस्याकारस्य संवृतोच्चारणम् इष्टं। तत् कथं नाम, आ इति वचनस्य स्थाने अ इति वक्तव्यं। मात्रायाम् अत्र भेदः न प्रदर्शितः, परं तु प्रयत्ने भेदः प्रदर्शितः। एकत्र आ इत्यत्र विवृतोच्चारणम् अस्ति, आ आ आ सर्वत्र विवृतोच्चारणं, परं तु अ इति यद् महाराष्ट्रस्य जनाः वदन्ति सञ्जय उवाच इति, तत्र संवृतोच्चारणं। द्राविडजनाः सञ्जय उवाच इदमपि संवृतोच्चारणं, द्वेधापि अविवृतत्वं स्पष्टमस्ति। संवृतत्वं कतरमिति जनाः सप्रमाणं न वक्तुं प्रभवन्ति, परन्तु द्वेधापि अहं मन्ये साधु इति। अस्तु, तर्हि कथं वक्तव्यं? पुनर्वच्मि, सञ्जय उवाच इति वक्तव्यं, न तु सञ्जय उवाच सौतिरुवाच इति न, सौतिरुवाच इति, आ इति न, अ इति। मुखं संवृतं स्यात्, संवृतं विवृतं। संवृतं यदा भवति तदा ह्रस्वस्याकारस्य उचितम् उच्चारणं भवति। पश्यत सञ्जय उवाच मुखम् एवम् उद्घाटितमस्ति। वस्तुतः कण्ठे स प्रयत्नः भवति, परन्तु ओष्ठयोः अपि किञ्चित् दृश्यते। ओष्ठानुगुणं कण्ठस्यापि परिवर्तनं भवति। अस्तु, एवं संवृतोच्चारणम् अ इति, आ इति विवृतोच्चारणं, रामा रमा विवृतोच्चारणं, रमा राम राम रम संवृतोच्चारणं, विवृतोच्चारणं संवृतोच्चारणम्। अस्तु, अनेन अकारस्येष्टस्योच्चारणस्य विषये मम अभिप्रायः स्पष्टः जातः इति मन्ये। अधुना अहं विरमामि। नमो नमः।